ನಮಸ್ಕಾರ ಭಕ್ತರೇ, ಇವತ್ತು ಅಖಂಡ ಸೌಭಾಗ್ಯತ್ವವನ್ನು ಕೊಡುವ ದಿನ. ಅಂದರೆ ಇವತ್ತು ವಟಸಾವಿತ್ರಿ ವ್ರತದ ದಿನ. ಈ ದಿನ ನಾವು ಈ ವಟವೃಕ್ಷದ ಮಂತ್ರವನ್ನು ಭಕ್ತಿಯಿಂದ 108 ಬಾರಿ ಕೇಳಿದರೆ ಪತಿಯ ಜಾತಕದಲ್ಲಿರುವ ಮೃತ್ಯುಕಂಟಕಗಳೆಲ್ಲ ಪರಿಹಾರವಾಗಿ ಪತಿಯ ಆಯುಷ್ಯ ವೃದ್ಧಿಯಾಗುತ್ತದೆ. ಜೊತೆಗೆ ಈ ಮಂತ್ರ ಸಂತಾನ ಭಾಗ್ಯವನ್ನು ಕೊಟ್ಟು ಮನೆಯಲ್ಲಿ ಹಾಗೂ ಜೀವನದಲ್ಲಿ ಸುಖವನ್ನು ತುಂಬುತ್ತದೆ. ಇವತ್ತು ತುಳಸಿ ತಾಯಿಗೆ 7 ಅಥವಾ 21 ಪ್ರದಕ್ಷಿಣೆಯನ್ನು ಹಾಕಿ ತುಳಸಿ ತಾಯಿಯ 2 ಕಡೆ ತುಪ್ಪದ ದೀಪವನ್ನು ಹಚ್ಚಿ. ಮನೆಯ ಹತ್ತಿರ ಆಲದ ಮರ ಇದ್ದರೆ ಆ ವೃಕ್ಷಕ್ಕೂ ತುಳಸಿ ಕಟ್ಟೆಗೆ ಹಾಕಿದಷ್ಟೇ ಪ್ರದಕ್ಷಿಣೆಯನ್ನು ಹಾಕಿ. ಜೊತೆಗೆ ಮರಕ್ಕೆ ಅಗರಬತ್ತಿ ಹಾಗೂ ದೀಪವನ್ನು ಹಚ್ಚಿ ಬನ್ನಿ. ಈ ಮಂತ್ರವನ್ನು ಇವತ್ತು ಬೆಳಿಗ್ಗೆ ಹಾಗೂ ಸಂಜೆ ಕೇಳಿದರೆ ಉತ್ತಮ. ಇವತ್ತಿನ ಭಗವದ್ಗೀತೆಯ ಜ್ಞಾನ ಹೀಗಿದೆ. ಭಗವದ್ಗೀತೆಯ ಬಗ್ಗೆಯೇ ಈ ಶ್ಲೋಕದಲ್ಲಿ ಶ್ರೀಕೃಷ್ಣ ದೇವರು ಹೇಳುತ್ತಿದ್ದಾರೆ. ಶ್ಲೋಕವು ಹೀಗಿದೆ: ವೇದೇಷು ಯಜ್ಞೇಷು ತಪಃಸು ಚೈವ ದಾನೇಷು ಯತ್ಪುಣ್ಯಫಲಂ ಪ್ರದಿಷ್ಟಂ ಅತ್ಯೇತಿ ತತ್ಸರ್ವಮಿದಂ ವಿದಿತ್ವಾ ಯೋಗೀ ಪರಂ ಸ್ಥಾನಮುಪೈತಿ ಚಾದ್ಯಂ. ಈ ಶ್ಲೋಕದ ಅರ್ಥ ಹೀಗಿದೆ: ಈ ಜ್ಞಾನವನ್ನು ಯೋಗಿಯು ಪಡೆದನೆಂದರೆ ವೇದಗಳಲ್ಲಿಯೂ ಯಜ್ಞಗಳಲ್ಲಿಯೂ ತಪಸ್ಸುಗಳಲ್ಲಿಯೂ ದಾನಗಳಲ್ಲಿಯೂ ಹೇಳಿರುವ ಪುಣ್ಯಫಲವನ್ನು ಮೀರಿ ಅದರಾಚೆಗಿರುವ ಪರಮಸ್ಥಾನವನ್ನು ಹೊಂದುವನು ಎಂದು. ಭಕ್ತರೇ, ನೀವು ಚಾನಲಿಗೆ ಹೊಸದಾಗಿ ಬಂದಿದ್ದರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ಹತ್ತಿರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಅನ್ನು ಪ್ರೆಸ್ ಮಾಡಿ. ಮಂತ್ರ ಕೇಳುವಾಗ ಓಂ ವಟವೃಕ್ಷಾಯ ನಮಃ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ ಮತ್ತು ವಿಡಿಯೋಗೆ ಲೈಕ್ ಮಾಡಿ. ಭಕ್ತರೇ, ಕಣ್ಣು ಮುಚ್ಚಿ ಮಂತ್ರವನ್ನು ಪೂರ್ತಿ 108 ಬಾರಿ ಕೇಳಿ. ಪುತ್ರಾನ್ ಪೌತ್ರಾಂಶ್ಚ ಸೌಖ್ಯಂ ಚ ಗ್ರಹಾಣಾರ್ಘ್ಯಂ ನಮೋಸ್ತುತೇ. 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 पुत्रान् पौत्रांश्च सौख्यं च ग्रहाणार्घ्यं नमोऽस्तु ते। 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 पुत्रान् पौत्रांश्च सौख्यं च ग्रहाणार्घ्यं नमोऽस्तु ते।